नमस्कार। जैसे कि हम जानते हैं, हमारे विश्व में अनेक भाषाएं बोली जाती हैं और हर एक भाषाओं की उत्पत्ति संस्कृत भाषा से हुई है, इसलिए संस्कृत भाषा को भाषाओं की जननी मानते हैं। तो ये कार्यक्रम साश्वती प्रथम भाग एकादश वर्गाय संस्कृतस्य पाठ्य पुस्तकम के नवम पाठ विज्ञान नौका से लिया गया है। प्रिय छात्रा, सुप्रभातम्। भवन्तः सर्वे जानन्ति किं सागरे काः तरन्ति? आम्, नौका। नौका इति पदस्य कानिचित् पर्यायपदानि वदन्तु। अति समीचीनम्। जलयानम्, जलपोतः, समुद्रकटकः, नौः इत्यादिनि। किं भवन्तः सर्वे विज्ञाननौका इति विषये जानन्ति? न। अस्तु, अद्य वयं विज्ञाननौका इति विषये पठिष्यामः। अधुना द्वितीयं श्लोकं पाठयामि। श्लोकस्य अन्वयः भवति मानवानां कृते वर्तमानस्थितिः प्रत्यहं दुर्निमित्तैव संलक्ष्यते। यत्र कुत्रापि शान्तिः समुद्वेक्ष्यते तत्र विध्वंसबीजं समायोज्यते। सर्वनाशार्थ विद्येव विद्योतते स्वार्थरक्ष्यावलम्बोऽपि नो चिन्त्यते। विज्ञाननौका समानीयते ज्ञानगंगा विलुप्तेति नालोक्यते। पदपरिचयः। छात्रः, भवन्तः सर्वे पश्यन्ति किम्? अत्र कानिचित् पदानि क्रियापदानि सन्ति। उत्तरं यच्छन्तु। क्रियापदानि? आम्, संलक्ष्यते। पुनः? समायोज्यते। अस्तु, अतिशोभनम्। विद्योतते, शोभनम्। चिन्त्यते, समुद्वेक्ष्यते। आम्, एतानि सर्वाणि क्रियापदानि सन्ति। संलक्ष्यते, अत्र उपसर्गः कः? सम उपसर्गपूर्वकं लक्ष्यधातोः लट् लकारे प्रथमपुरुषेकवचने रूपं भवति संलक्ष्यते। एतत्तु कर्मवाच्यरूपम् अस्ति। अस्मिन् श्लोके कानिचित् सन्धिपदानि वदन्तु। कुत्रापि विच्छेदं कुरुत। कुत्र प्लस अपि, अतिशोभनम्। दुर्निमित्तैव, अस्य सन्धिविच्छेदं कुरुत। दुर्निमित्ता प्लस एव। अस्तु, समीचीनम्। वर्तमानस्थितिर्मानवानाम्, अत्र तु रेफ इति दृश्यते, अस्य सन्धिविच्छेदं कुरुत। वर्तमानस्थितिः प्लस मानवानां, कः तत् रेफः? अस्तु, विसर्गस्य र इति वर्णे परिवर्तनं, विसर्गस्य रत्वमत्र जातम्। अतिशोभनम्। अस्मिन् श्लोके कानिचित् समासयुक्तपदानि अपि सन्ति। एकम् उदाहरणं यच्छतु श्लोकादेव चित्वा। न जानन्ति किम्? उत्तरं यच्छन्तु। प्रत्यहम्, अस्तु, अस्य विग्रहं कुरुत। अहः अहः प्रति प्रत्यहं, समासस्य नाम किम्? अव्ययीभावसमासः। अतिशोभनम्। विध्वंसबीजम्, अत्र अस्य विग्रहं कुरुत। विध्वंसस्य बीजं, षष्ठी तत्पुरुषसमासः अत्र। मानवकृते, मानवानां कृते, अत्रापि षष्ठी तत्पुरुषसमासः। अधुना अहम् अस्य श्लोकस्य भावार्थस्पष्टीकरणं करोमि। अस्मिन् श्लोके कवेः इति चिन्ता अस्ति यत् कथं विश्वे शान्तिस्थापनं स्यात्। विज्ञानस्य दुष्प्रयोगेण मानवानां स्थितिः
विषमा जाता, सर्वत्र अशांतिरेव विराजते, यत्र कुत्रापि वा शांतिः परिलक्ष्यते तत्रापि दुष्टजनैः विनाशस्य बीजवपनं क्रियते। अद्य विज्ञानं सर्वनाशाय एव भवति, सर्वरक्षायै तु न। आधुनिके युगे जनाः अधिकं तु विज्ञानाश्रिताः भवन्ति न तु ज्ञानाश्रिताः। अतः कविः कथयति, ज्ञानगंगा शनैः शनैः समाजात् विलुप्ता भवति। अधुना द्वितीय श्लोकाधारित प्रश्नान् पृच्छामि, उत्तरं यच्छन्तु। एकपदेन उत्तरत: मानवानां कृते वर्तमानस्थितिः कीदृशी? उत्तरं: दुर्निमित्त। यत्र कुत्रापि का समुद्विक्ष्यते? श्लोकपठनं कृत्वा उत्तराणि यच्छन्तु। श्लोके एव उत्तरम् अस्ति, श्लोकपठनं कुरुत, उत्तराणि यच्छत। आम, शान्तिः, पूर्णवाक्येन उत्तरत। कुत्र विध्वंसबीजः समायोज्यते? यत्र कुत्रापि शान्तिः समुद्विक्ष्यते तत्र विध्वंसबीजः समायोज्यते। निर्देशानुसारम् उत्तरत: अस्मिन् श्लोके मनुजानाम् अस्य पदस्य किं पर्यायपदं प्रयुक्तम्? मनुजानाम् इति अर्थे किं पर्यायपदं प्रयुक्तम्? मनुष्याणाम् अथवा नराणाम् अथवा मानवानां श्लोके किं प्रयुक्तम्? आम्, उत्तरं मानवानां। अधुना तृतीयश्लोकस्य अर्थस्पष्टीकरणं करोमि। अस्मिन् श्लोके कवेः इति चिन्ता अस्ति यत् कथं विश्वे शान्तिस्थापनं स्यात्। विज्ञानस्य दुष्प्रयोगेण मानवानां स्थितिः विषमा जाता, सर्वत्र शान्तिरेव विराजते, यत्र कुत्रापि वा शान्तिः परिलक्ष्यते तत्रापि दुष्टजनैः विनाशस्य बीजवपनं क्रियते। अद्य विज्ञानं सर्वनाशाय एव भवति, सर्वरक्ष्याय तु न। आधुनिकयुगे जनाः अधिकं तु विज्ञानाश्रिताः भवन्ति न तु ज्ञानाश्रिताः। अतः कवि कथयति, ज्ञानगंगा शनैः शनैः समाजात् विलुप्ता भवति।